कारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे एतदस्ति 38तमं सत्रम्। वयं पूर्वतने सत्रे पञ्चम अध्यायस्य परिशीलनं समापितवन्तः। अस्मिन् सत्रे वयं षष्ठ अध्यायस्य परिशीलनस्य आरम्भं कुर्मः। अस्मिन् अध्याये क्रियापदानां विषये चिन्तनं क्रियते। तिङन्तरूपाणि तथैव कृदन्तरूपाणि च एतेषां विषये परिशीलनं क्रियते अस्मिन् षष्ठे अध्याये। तत्र प्रथमं वाक्यमस्ति, एषा लेखनी आपणे मिलति। कश्चन जनः एकां सुन्दरीं लेखनीं गृहीतवान् अस्ति। अन्यः पृच्छति, अहमपि एतादृशीमेव लेखनीं क्रेतुमिच्छामि, कुत्र मिलति? तस्य प्रश्नः। एतस्य उत्तरमस्ति, एषा लेखनी आपणे मिलति इति। किन्तु मिलति इति प्रयोगः अस्थाने। किं वक्तव्यं तर्हि? एषा लेखनी आपणे प्राप्यते इति वक्तव्यम्। सामान्यतः हिंदी भाषायाम् एतादृशं यत्किंचित् मिलता है इति शब्दस्य प्रयोगः क्रियते। तदेव अनुकुर्वन्तः मिलति इति वदन्ति बहवः। किन्तु तथा न वक्तव्यम्। एतादृशं वस्तु लेखनी वा आपणे प्राप्यते इति वक्तव्यम्। किमर्थम् इति चेत् मिलधातोः संगमनम् अर्थः स च अत्र न अपेक्षितः। द्वयोः वस्तुनोः अथवा मम तस्य वस्तुनः संगमनम् अत्र इष्टं नास्ति। अत्र अर्थः अन्यः। प्राप्तिः अत्र इष्यते। अतः तदर्थकः धातुः, प्राप्त्यर्थकः धातुः प्रयोक्तव्यः। एतदत्र स्मर्तव्यं यत् प्राप्यते, लभ्यते इत्यादयः संस्कृतभाषायां कर्मणि प्रयोगाः। प्राप्यते, लभ्यते, मया पत्रं प्राप्यते, मया पुस्तकं लभ्यते इत्येवं एषः कर्मणि प्रयोगः। तृतीयान्तं कर्तृपदम् अत्र अध्याहर्तव्यम्। यदि कर्तृपदम् उच्चारितं नास्ति तद् अध्याहर्तव्यं भवति। तृतीयान्तं कर्तृपदम् अध्याहर्तव्यम्। यदि कर्तरि प्रयोगः एव इष्यते तर्हि एतां लेखनीं भवान् अथवा भवती आपणे लभते अथवा लब्धुम् अर्हति इति वाक्यं प्रयोक्तव्यं स्यात्। तदपेक्षयापि कर्मणि प्रयोगस्य प्रयोगः एव वरम्। एषा लेखनी आपणे लभ्यते, आपणे प्राप्यते। क्रियापदम् उच्चारितं नास्ति, तस्य अध्याहारः करणीयः भवेत्। अग्रिमं वाक्यमस्ति, ह्यः भवत्याः सखी मां मिलितवती। एका अन्यां सखीम् उद्दिश्य वदन्ती अस्ति,
भवत्याः सखी ह्यः मां मिलितवती। अत्रापि माम् इति न वक्तव्यम्, मया इति तृतीयान्तं रूपं प्रयोक्तव्यम्। किमर्थम् इति चेत् मिलतिः नाम मिलसंगमने धातुः अकर्मकत्वेन एव प्रयुक्तः दृश्यते लोके। प्रयोगः यथा गंगा यमुनया मिलति। प्रसिद्धम् इदम् उदाहरणमस्ति। हिमालयतः गंगा अपि आगच्छति, यमुना अपि आगच्छति। तीर्थराज प्रयाग क्षेत्रे गंगा यमुनया मिलति, संगमं प्राप्नोति इत्यर्थः, संगता भवति इत्यर्थः। तस्य अकर्मकत्वात् एव कर्तरिक्तः मिलिता इत्यादि कर्तरिक्त प्रत्ययः भवति। तथा हि मिलितेषु मिथो योद्धुं दन्तिषु इति कुमारसंभवेपि प्रयोगः अस्ति। सकर्मकत्वे तो कर्तरिक्तः सुदुर्लभः। सकर्मकत्वेन कर्तरि प्रयोगः सः अतीव सुदुर्लभः अस्ति। जगन्नाथस्य प्रयोगो यथा, जगन्नाथस्य प्रसिद्धं काव्यं गंगालहरी, तस्मिन् काव्ये तेन प्रयोगः कृतः अस्ति। प्रभाते स्नान्तीनां नृपतिरमणीनां कुचतटी गतो यावन्मातः मिलति तव तोयैर्मृगमदः। तव तोयैः मिलति इति तृतीयाविभक्तेः प्रयोगः एव जगन्नाथेन कृतः अस्ति। अतः किं निश्चितं, मां मिलति इति द्वितीयाविभक्तेः प्रयोगः न उचितः, मया मिलति इति प्रयोगः उचितः। सः मां मिलति इति सकर्मक प्रयोगः शिष्टैः प्रयुक्तः यदि दृष्टः स्यात्, न एवमपि सकर्मकत्वेन कुत्रापि शिष्टः प्रयोगः कृतः अस्ति इति कश्चन उक्त्वा शिष्टप्रयोगमपि दर्शयति चेत् तदा तु तर्हि संगमनस्य अंगभूतां प्राप्त्यर्थकतां मनसि निधाय सकर्मकत्वं समर्थनीयं भवति। गंगा यमुनया मिलति इत्युच्यते। मिलति इत्युक्ते किं? गंगा यमुनया संगता भवति। संगमः इत्युक्ते तत्र प्राप्तिः अस्ति एव आरम्भे इति कृत्वा प्राप्तिमपि मनसि निधाय सकर्मकत्वं समर्थनीयं भवेत्। एतद् किञ्चित् प्रयासेन साधनीयमस्ति। कुत्रापि प्रयुक्तमस्ति चेत् स्थितस्य गतिः चिन्तनीया इति न्यायेन किमपि वक्तव्यं भवेत्। अन्यथा तु तृतीयाविभक्तेः प्रयोगः एव वरम् इति ग्रन्थकारस्य आशयः। अग्रिमं वाक्यं परिशीलयामः। क्रियापदद्वयं युगपत् परिशील्यते। अहं श्वः मिलिष्यामि। रमेशः सप्ताहानन्तरं पत्रं लिखिष्यति। समानता इष्यते चेत् अहमपि सप्ताहानन्तरं पत्रं लिखिष्यामि। मिलिष्यामि, लिखिष्यामि एवं न वक्तव्यम्। मेलिष्यामि, लेखिष्यामि अथवा लेखिष्यति इति च साधु। किमर्थम् इति चेत् मिल धातोः, मिलसंगमने इति धातोः
लिख धातोः लिख अक्षरविन्यासे इति धातोश्च लट् लोट् लङ् विधिलिङ् शत्र इत्येतान् विहाय इतरत्र सर्वत्र गुणः स्यात् एव। एतेषु लकारेषु न भवति। लट् लकारे मिलति इति रूपं, लोट् लकारे मिलतु इति रूपं, लङ् लकारे अमिलत् इति रूपं, विधिलिङ् लकारे मिलेत् इति रूपं, शत्रन्त प्रयोगे पुल्लिङ्गे मिलन्निति स्त्रीलिङ्गे मिलन्ति इति रूपम्। एतानि स्थानानि विहाय अन्यत्र सर्वत्र गुणः स्यात् एव। केन इति चेत् पुगन्त लघुपदस्य च इति सूत्रेण। अतः मिलिष्यति लिखिष्यति इति रूपे असाधुनी एव। मिलति लिखति इत्यत्र गुणः नास्ति। एतौ धातु षष्ठे गणे स्तः। षष्ठगणस्य विकरणप्रत्ययः शः। शितः निद्वद्भावः गुणनिषेधश्च विहितः अस्ति। अतः शिति प्रत्यये परे गुणः न, अन्यत्र तो गुणः एव इति ज्ञेयम्। कौमुदी व्याख्याने तत्त्वबोधिन्याम् एवं लिख्यते। लिखितुं लिखिष्यति इति प्रयोगः प्रामादिकः। कुत्रचित् एवं प्रयोगः श्रूयते चेत् लिखितुम् इति अस्ति प्रयोगः। कुवलयानंद ग्रंथे नरेन्द्रस्ते गुणान् वक्तुं लिखितुं हैहयादिपः। लिखितुम् इत्येव प्रयोगः अस्ति। यदि कुत्रचित् एवं प्रयोगः दृश्यते, लिखितुं लिखिष्यति इति यदि प्रयोगः दृश्यते, तर्हि सः प्रयोगः प्रामादिकः एव, प्रमादवशात् जातः स्यात्। यत्तु कैश्चित् कुटस्यादिः कुटादिः इत्येवमादिक्रमेण लिखितुम् इति समर्थितं। केचन समर्थितवन्तः सन्ति। कथमपि कैश्चित् एवं यत् समर्थितं तद् असाधु असत्। लिखिता लेखिष्यति इत्यादौ गुणनिषेधापत्तेः। एवं क्रियते चेत् तत्रापि गुणनिषेधः करणीयः भविष्यति इति आपतति, न च इष्टापत्तिः। अतः शकुनिष्वालेखने इति सौत्रप्रयोगः अपि विरुध्यते तथा क्रियते चेत्। तस्मात् गुणनिषेधः कैश्चित् समर्थितं यत् तत् असत् इति सिद्धम्। अतः अत्र सर्वत्र गुणेन भाव्यमेव। अतः मेलिष्यति लेखिष्यति इत्येव वक्तव्यम्। अग्रिमं वाक्यमस्ति। द्वौ परस्परं मिलतः सम्भाषणं कुरुतः, ततः प्रस्थानसमये एकः अन्यं वदति, आवयोः पुनः मिलनं कदा भवेत्? पुनः मिलनं कदा भवेत् इति। मेलनम् इति प्रयोगः वरम्। अतः एव वयं वदामः, सम्भाषणशिबिराणि भवन्ति अस्माकम्, अनन्तरं साप्ताहिकमेलनम् इति वदामः। साप्ताहिकमिलनम् इति प्रयोगस्य अपेक्षयापि साप्ताहिकमेलनम् इति प्रयोगः वरम् इति। मेलनम् इति प्रयोगः वरम्। किमर्थमिति चेत् मिलधातोः लुटि अनादेशे पुगन्तलघुपदस्य च इति सूत्रेण गुणे कृते मेलनम् इति रूपम्। किन्तु क्वाचित्कतया
मिलनम् इति प्रयोगाः अपि दृश्यन्ते क्वाचित्कतया। पूर्वं कदाचित् एषः शब्दः यदा उक्तः आसीत् कस्यचित् प्रश्नः आसीत् क्वाचित् कथा नाम किम् इत्युक्ते क्वचिदेव दृश्यते तादृशः प्रयोगः क्वाचित् कथा। अतः क्वाचित् कथया मिलनम् इति प्रयोगाः अपि दृश्यन्ते। कथम् इति चेत् परिमिलनमप्राप्य हरितम्। वस्तुतः ध्वन्यालोके किञ्चन पद्यम् उदाहृतमस्ति। तनोर्मध्यस्यान्तः परिमिलनमप्राप्य हरितम् इदं व्यस्तन्यासम् इत्यादि किञ्चन पद्यमस्ति। तत्र परिमिलनम् अप्राप्य हरितम्, मिलनशब्दस्य प्रयोगः तत्र कृतः दृश्यते। तथैव मुक्तां शुजालमिलनात् रुचिरैः प्रवालैः इति पादुकासाहस्रम् इत्यस्मिन् ग्रन्थे कुत्रापि प्रयोगः कृतः अस्ति। एवं यद्यपि क्वाचित्कतया प्रयोगः दृश्यते तदा तत्तद्व्याख्यासु संज्ञापूर्वको विधिः अनित्यः इति गुणनिषेधः इति प्रतिपादितम् अस्ति। स्थितस्य गतिः चिन्तनीया इति केनचित् प्रकारेण गुणनिषेधः अतः मिलनम् इत्येव रूपम् इति प्रतिपादितम् अस्ति। बोपदेव व्याकरणे मुग्धबोधे तु मिलधातोः कुटादित्वम् अङ्गीकृत्य कुटादिगणे तस्य प्रवेशं कृत्वा गाङ्कुटादिभ्यो अनिण् इति निद्वद्भावेन गुणनिषेधः साधितः अस्ति। महता प्रयत्नेन एतेषां गुणनिषेधः कृतः चेत् मिलनम् इत्येव भवति इति गुणनिषेधः साधितः अस्ति। यद्यपि मिलनम् इत्यस्य साधुत्वं मार्गान्तरेण प्रतिपादितं तथापि स च प्रयोगः क्वाचित्कः क्वचिदेव दृश्यते इति न विस्मर्तव्यम्। अतः मेलनम् इति प्रयोगः एव वरम्। अतः वयं महतीं चिन्ताम् अकुर्वन्तः मेलनम् इत्येव प्रयोगं कुर्मः। अग्रिमं वाक्यम् अस्ति। कश्चन जनः लेखनी कुत्रापि नष्टा इति मन्ये पुनः पुनः अन्वेषणं कुर्वन् अस्ति। अत्र अस्ति वा तत्र अस्ति वा इति अन्वेषणं कुर्वन् अस्ति। तमुद्दिश्य एतद् वाक्यं प्रयुज्यते। ततः आरभ्य किम् अन्विषति भवान्? ततः आरभ्य भवान् किम् अन्विषति? अन्विषति इति अपशब्दः। अन्विष्यति इति प्रयोक्तव्यम्। अन्विषति न अन्विष्यति, यकारसहितं रूपम्। अन्विष्यति इति प्रयोक्तव्यम्। अनु उपसर्गपूर्वकः गत्यर्थकः इष धातुः चतुर्थगणीयः। चतुर्थे गणे अयं धातुः पठितः अस्ति। चतुर्थगणीयानां विकरणप्रत्ययः श्यन्, श्यन् विकरणम्। अतः लटि यकारः श्रूयते एव। यदि सः षष्ठे गणे स्यात् तर्हि अन्विषति इति यकाररहितं रूपं स्यात्, किन्तु सः षष्ठे गणे नास्ति, चतुर्थे गणे अस्ति। किन्तु तथा तु नास्ति। अतः अन्विष्यति इत्येव साधु। तो बहूनां मुखात् अन्विषति, अहम् अन्विषामि इत्यादयः प्रयोगाः श्रूयन्ते। किन्तु जागरूकता वोढव्या। अन्विष्यति अथवा अन्विष्यामि, अहम् अन्विष्यामि एवं यकारसहितस्य रूपस्येव प्रयोगः
वरम्। किन्तु अत्र अन्योपि कश्चन सरलः मार्गः अस्ति। यकाररहितं रूपमेव प्रयोक्तुम् इच्छामि इति कश्चित् वदति चेत् तदा अन्विषति इति न वदतु, अन्वेषयति, अन्वेषयामि इति प्रयोगं कर्तुं शक्नोति। तादृशः प्रयोगः काव्येषु अपि कृतः अस्ति। यथा अलङ्कारशास्त्रे प्रसिद्धम् एकं पद्यमस्ति, हनूमन्नाटकस्य पद्यं। तत्र मेघनादः वदन्नस्ति लक्ष्मणम् उद्दिश्य, सौमित्रे तिष्ठपात्रं त्वमसि न हि रुषो नन्वहं मेघनादः, किञ्चिद्ब्रूभङ्गलीला नियमितजलधिं राममन्वेषयामि। मेघनादः वदन्नस्ति, अहं रामस्य अन्वेषणं कुर्वन्नस्मि, राममन्वेषयामि। अन्विष्यामि इत्यर्थे एव मेघनादः रामम् अन्वेषयामि इति प्रयोगं कृतवान् अस्ति। अतः वयं यदि यकारसहितस्य रूपस्य उच्चारणे क्लेशः अस्ति इति वा अन्येन केनचित् कारणेन तद्रहितमेव रूपं वक्तुम् इच्छामः चेत् अन्वेषयामि इति प्रयोक्तुं शक्नुमः एव। अग्रिमं वाक्यमस्ति, अपघातवार्तां श्रुत्वा को वा न खिद्यति। मार्गे घट्टनं भवति, अत्र अपघातः इति शब्दः उच्यते तस्मिन् अर्थे। अपघातवार्तां श्रुत्वा को वा न खिद्यति। खिद्यति इति अशुद्धम्, खिद्यते इति प्रयोक्तव्यं। खिद्यते दैन्यार्थकः चतुर्थगणीयः खिदधातुः, खिददैन्ये इति धातुः आत्मनेपदी, अतः खिद्यते इत्येव प्रयोक्तव्यं। खिद्यते लोट्लकारे खिद्यताम् युष्मत् शब्दस्य प्रयोगः कृतः चेत् त्वं मा खिद्यस्व एवमेव प्रयोगः करणीयः। खिद्यते इति खिदधातुः आत्मनेपदी, अतः खिद्यते इत्येव वक्तव्यं, खिद्यति इति न वक्तव्यम्। अग्रिमं, तौ सहोदरौ वैरिणौ इव युध्यतः। सहोदरयोर्मध्ये सर्वदा युद्धं प्रचलति। कश्चन वदन्नस्ति, तौ सहोदरौ वैरिणौ इव युध्यतः इति। युध्यतः इति अपशब्दः, युध्येते इति प्रयोक्तव्यम्। यदि परस्मैपदी स्यात् युध्यति, युध्यतः, युध्यन्ति, तदा युध्यतः इति प्रयोगः साधुः स्यात्। किन्तु युध्यते इत्यस्ति, अतः युध्यते द्विवचने युध्येते इति वक्तव्यम्। युध्यतः इति अपशब्दः, युध्येते इति प्रयोक्तव्यम्। संप्रहारार्थकः चतुर्थगणीयः युध धातुः आत्मनेपदी, युध संप्रहारे इति धातुः आत्मनेपदी, अतः युध्येते इत्येव साधु। यद्यपि युद्धम् इच्छति इति युध्यति इति क्यचं विधाय, युद्धम् इच्छति इति युद्धशब्दात् अनन्तरं क्यच् प्रत्ययः, अतः युद्धम् इच्छति इति युध्यति इति साधयामः इति कश्चित् वदति चेत्
यद्यपि युद्धम् इच्छति इति युध्यति इति क्यचं विधाय कौमुद्यां निष्पत्तिः दर्शिता, तथापि आत्मनेपदिनः प्रयोगः एव वरम्। आत्मनेपदिनः प्रयोगः एव वरम्। युध्येते इत्येषः द्विवचनान्तप्रयोगः। पूर्वतने वाक्ये तौ सहोदरौ वैरिणौ इव युध्येते द्विवचनान्तप्रयोगः इति स्मर्तव्यम्। अग्रिमं वाक्यम् अस्ति, पिता दण्डेन बालान् भाययति। बालाः अत्यधिकं कोलाहलं कुर्वन्तः सन्ति। पितुः कोपः आगतः, अतः सः दण्डं गृहीत्वा दण्डेन बालान् भाययति। क्षन्तव्यं वाक्यमस्ति भापयति। पिता दण्डेन बालान् भापयति। भापयति इति अशुद्धं, भाययति इति प्रयोक्तव्यं। भाययति इति मया आरम्भे उच्चारितं, भाययति इति शुद्धमेव। भापयति इति न वक्तव्यं, भाययति इति प्रयोक्तव्यं। भयार्थकात् भी धातोः निच् इष्यते अत्र। प्रयोजकात् भयं चेदेव आकारः पुक् च, तदा आत्मनेपदित्वम् अपि। प्रयोगो यथा मुण्डो भाययते। मुण्डः अस्ति, सः मुण्डः स्वयमेव भीतिं जनयति, मुण्डः भाययते। अत्रैव भीषयते इत्यपि प्रयोक्तुं शक्यं। भाययते इति स्थाने भीषयते इत्यपि प्रयोक्तुं शक्यं। प्रयोजकेतरस्मात् यदा भयं तदा आकारः पुक् च न। नित्यम् आत्मनेपदित्वम् अपि न, उभयपदित्वं तदा। उभयपदित्वम् अस्ति चेत् उभयमपि वक्तुं शक्यते। भाययते इति भाययति इत्यपि उभयतापि वक्तुं शक्यते। किन्तु अत्र तु भापयति इति तु कथमपि न वक्तव्यम्। भाययति इति वा भाययते इति वा वक्तुं शक्यते। अग्रिमं वाक्यम्, अध्यापकः किमपि एकं वाक्यं वदति, तदेव वाक्यं भवन्तः सर्वेपि वदन्तु इति वदति। छात्राः सर्वेपि वदन्ति। छात्राः अध्यापकस्य वाक्यम् उच्चरन्ति, उच्चारणं कुर्वन्ति इत्यर्थे छात्राः सर्वे अध्यापकस्य वाक्यम् उच्चरन्ति। उच्चारयन्ति इति प्रयोक्तव्यम्। उच्चरन्ति न उच्चारयन्ति। उत्पूर्वकः गत्यर्थकः चरधातुः। चर गतौ इत्येव धातुः। उत् इति उपसर्गः। उत्पूर्वकः गत्यर्थकः चरधातुः अकर्मकः। सकर्मकत्वे तु आत्मनेपदित्वम् उदश्चर सकर्मकात् इति सूत्रेण। सकर्मकत्वे तु उल्लङ्घ्य गच्छति इत्यर्थः। अकर्मकत्वे तु उद्गच्छति निर्गच्छति इति अर्थः। अतः शब्दः उच्चरति, तम् अन्यः उच्चारयति। इत्युक्ते कस्यचित् मुखात् शब्दः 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 एव कर्ता, शब्दः उच्चरति, अनन्तरम् अन्यः उच्चारयति। भाष्येऽपि
निजन्तप्रयोगः एव प्रयुक्तः दृश्यते। येनोच्चारितेन सास्ना लाङ्गूल ककुद खुर विषाणीनां संप्रत्ययः भवति सः शब्दः। शब्दः नाम कः इति चेत् यस्य उच्चारणं यदा क्रियते तावता एव सास्ना लाङ्गूल ककुद खुर विषाण सहितानां संप्रत्ययः ज्ञानं भवति सः शब्दः इति कथ्यते इति। तत्त्वबोधिन्यां लिख्यते ण्यन्तस्तु उच्चारणवृत्तिः सकर्मकः उच्चारयति निस्सारयति इत्यर्थः इति। अतः शब्दस्य उच्चारणं यदा उच्चारणं करोति तस्मिन् अर्थे उच्चारयति इत्येव प्रयोगः अस्ति। रामायणे प्रयोगः यथा उच्चारयति कल्याणीं वाचं हृदयहारिणीं। हनुमान् आगत्य रामलक्ष्मणाभ्यां सह संभाषणं करोति। तदा श्रीरामः तस्य हनुमतः वाक्कौशलं कीदृशम् अस्ति इति लक्ष्मणम् उद्दिश्य वदति। तदा सः एतद् वाक्यं वदति, अयं हनुमान् उच्चारयति कल्याणीं वाचं हृदयहारिणीम्। उच्चरति इति न उच्चारयति इति प्रयोगं कृतवान् अस्ति। अतः तात्पर्यम् एतत् सिद्धं, बालकः शब्दम् उच्चारयति, उच्चरति इति न वक्तव्यम्। अग्रिमं वाक्यमस्ति, माता अन्नं परिवेशयति। भोजनसमये भोजनार्थं स्थालिकायाम् अन्नादीनां दानमिदस्ति, संस्थापनमिदस्ति, तस्य परिवेषणम् इति कश्चन शब्दः प्रयुज्यते। क्रियापदमेव प्रयुञ्ज्महे चेत् माता अन्नं परिवेशयति इति वयं वदामः। परिवेशयति इत्यत्र स्वार्थे निच् आश्रितः। वस्तुतः परि उपसर्गपूर्वकः व्याप्त्यर्थकः विशिलृधातुः जुहोत्यादिः। जुहोत्यादिगणे सः धातुः पठितः अस्ति। तस्य रूपाणि नितरां कठिनानि। साक्षात् इत्युक्ते अणिजन्तं रूपं यदस्ति तदेव प्रयोक्तव्यं चेत् महत् कष्टं। कथम् इति चेत् रूपाणि भवन्ति वेवेष्टि, वेविष्टः, वेविषति, वेवेक्षि, वेविष्टः, वेविष्टा, वेवेश्मि, वेविश्वः, वेविष्मः इत्येवं लट्लकारे रूपाणि भवन्ति। माता ओदनं परिवेवेष्टि, अहं किंचित् ओदनं परिवेवेष्मि। बहुविचिन्त्य वाक्यप्रयोगः करणीयः भविष्यति, महान् क्लेशः भविष्यति। अधीतशास्त्राः अपि एतेषां प्रयोगे प्रमाद्येयुः एव। ये शास्त्रम् अधीतवन्तः तेपि एतेषां प्रयोगे प्रमादं कुर्युः एव। किमुत लौकिकाः, साधारणाः लौकिकाः वयं किं वा कुर्याम। परिवेषणक्रिया तु दैनन्दिनव्यवहारे अस्ति। तदर्थं कश्चन धातुः तिङन्तरूपं वा आवश्यकमेव। प्रतिदिनं परिवेषणं करणीयमेव अस्ति, प्रतिदिनं भोक्तव्यमेव, तदर्थं परिवेषणं करणीयमेव। अतः एतद् क्रियापदम् आवश्यकमेव। अतः व्याकरणपरिधौ एव स्थितः मार्गः अत्र आश्रितः। तन्नाम स्वार्थे निच् कृतः। परिवेशयति इति यद् रूपमस्ति तद् निजन्तं रूपमस्ति, किन्तु निच् सर्वत्र
स्वार्थे न भवति, किन्तु अत्र स्वार्थे णिच् प्रयोगः कृतः अस्ति। तन्नाम स्वार्थे णिच् कृतः। अत्र प्रमाणं तु निवृत्तप्रेषणाद् धातोः प्राकृतेऽर्थे निजिष्यते इति प्राचीनानां वचनम्। क्वचित् प्रेरणार्थक णिच् प्रत्यये कृते अपि प्रेरणार्थक प्रतीतिः नास्ति इति एतस्य वचनस्य तात्पर्यम्। णिच् यद्यपि प्रेरणार्थे एव विहितः अस्ति, तथा चेदपि क्वचित् प्रेरणार्थकं तत्र न भासते, स्वार्थः एव भासते इति तेषाम् आशयः अस्ति। परिवेशयतेः वाक्ये प्रयोगे किञ्चित् ज्ञातव्यम् अस्ति। परिवेषणं नाम व्याप्तिः। भोजना तु आर्थिकी, तस्मात् ब्राह्मणान् अनेन अन्नेन परिवेशयति इति प्रयोगः एव शिष्टजुष्टः इति केचन वदन्ति, शिष्टसम्मतः इति केचन वदन्ति। चारुदेव शास्त्रिणः तु एतमेव प्रयोगं समर्थयन्तः अतिथिपतिः अतिथीन् परिविश्य इत्यादीन् प्रयोगान् दर्शयन्ति। तेषां दृष्ट्या भोक्तुः एव कर्मत्वं, यः भोजनं करोति सः एव कर्म, भोक्तुः एव कर्मत्वं न अन्नस्य। अतः माता अन्नं परिवेशयति इत्येतस्मिन् प्रयोगे विप्रतिपत्तिः तेषाम्। अतः माता अन्नं परिवेशयति इति प्रयोग विषये चारुदेव शास्त्रिणां विप्रतिपत्तिः अस्ति। यद्यपि ग्रन्थकारः एतावत् पर्यन्तं बहुषु प्रसंगेषु चारुदेव शास्त्रिणः एवम् अभिप्रयन्ति इति तेषां वचनमेव समर्थयन्नस्ति, किन्तु अत्र तु स्वविप्रतिपत्तिं ग्रन्थकारः दर्शयति। सः वदति, प्राचीनेषु प्रयोगेषु बहुत्र भोक्तुः कर्मत्वम् अन्नस्य करणत्वञ्च दृश्यते इति तु सत्यमेव। तथापि अन्नस्य कर्मत्वं सर्वथा निषिद्धं तु न। सिद्धान्तकौमुद्याः बालमनोरमा व्याख्यायां लिख्यते, भोजनपात्रे ओदन अपूपादि भोज्यद्रव्याणां स्थापनं परिवेषणम् इति। परिवेषणं नाम किं? वस्तुतः भोजनपात्रं, वयं तु स्थालिका इति इदानीं वदामः। भोजनपात्रे ओदनम् अपूपम् इत्यादीनां भोजनद्रव्याणां स्थापनमेव परिवेषणम् इति। यमो अपरिवेशणे इत्यस्य धातोः व्याख्यानावसरे एषः विषयः उक्तः अस्ति। तस्मात् अन्नस्यापि कर्मत्वं शास्त्रीयमेव इति सिद्धम्। अतः माता अन्नं परिवेशयति इति प्रयोगः न दोषाय। लोके तो अयमेव प्रयोगः आधिक्येन दृश्यते। सः प्रयोगः शास्त्रसम्मतः एव इत्यतः तस्य प्रयोगे न कोऽपि दोषः इति विभावयितुं शक्यम्। ग्रन्थकारस्य स्पष्टः आशयः अस्ति, वयं सर्वत्रापि अन्नं परिवेशयति माता, अहम् अन्नं परिवेशयामि, भवान् अन्नं परिवेशयतु इति वक्तुं शक्नुमः। तत्र दोषः नास्ति। अग्रिमं वाक्यमस्ति, भक्तः भगवन्तं प्रार्थयति। यद्यपि उपयाज्ञार्थकस्य अर्थधातोः आवर्गीयत्वेन आत्मनेपदित्वम् अर्थयते इति च रूपम्, तथापि प्रार्थयति इति तु न असाधुः। प्रार्थयते
प्रार्थये इति आत्मनेपदित्वेन एव प्रयोगः वरम् इति बहवः वदन्ति। प्रार्थयति इति न वक्तव्यम् इति तु ग्रन्थकारः वदति प्रार्थयति इति प्रयोगः अपि न असाधुः, इत्युक्ते भवितुमर्हति। प्रार्थयति इत्यपि प्रयोगः भवितुमर्हति। कौमुद्यामेव तस्य साधुत्वं साधितम् अस्ति। प्रार्थयन्ति शयनोत्थितं प्रियाः इति रघुवंशे कस्मिंश्चित् पद्ये अस्ति। इति कालिदासस्य प्रयोगः। परस्मैपदित्वलाभाय स्वार्थे निच् क्रियते। प्रार्थयन्ति इति परस्मैपदित्वेन प्रयोगः कृतः अस्ति। तत्र साधुत्व संपादनाय अत्र निजन्तं, स्वार्थे निजन्तं रूपम् एतत् इति साधनं क्रियते। निवृत्त प्रेषणात् धातोः प्राकृतेऽर्थे निजिष्यते इति भाष्योक्तिः। अनन्तरं नेरणौ इति सूत्रे अत्र प्रमाणम्। व्यापारहीनात् धातोः निचि कृते शुद्धेन तुल्यः अर्थः प्रतीयते इति तस्य वचनस्य तात्पर्यम्। इत्युक्ते निजन्तं रूपं भवतु अनिजन्तं रूपं भवतु, द्वयोरपि अर्थः समानः इति सिद्ध्यति इति तस्य तात्पर्यम्। अतः प्रार्थयति इति परस्मैपदी प्रयोगः न दोषाय। प्रार्थयते इति आत्मनेपदी प्रयोगस्तु प्रशस्ततरः। एवमुक्त्वापि कदाचित् भक्तः देवं प्रार्थयति इति कश्चन वदति चेत् तदपि अङ्गीकुर्मः। साधयितुं मार्गः अस्ति। तत्र स्वार्थे निच् कृतः अस्ति इत्यर्थः। निजन्तं रूपं प्रार्थयति इत्यपि भवति, प्रार्थयते इत्यपि भवति। अन्यथा तो प्रार्थयते इत्येव। अतः प्रार्थयते इति प्रयोगे एव ग्रन्थकारस्यापि नैर्भर्यम् इति वयम् अवगन्तुं शक्नुमः। तत्र पुनः कश्चन विषयः अस्ति। प्रार्थयन्ति इति माघस्य प्रयोगः इति कौमुद्याः व्याख्यायां तत्त्वबोधिन्यां मनोरमायां च लिखितम् अस्ति। तत्तु प्रामादिकम् एव। माघकाव्ये तादृशः प्रयोगः क्वापि न दृश्यते। प्रार्थयन्ति शयनोत्थितं प्रियाः इति माघकाव्ये अस्ति इति तत्र कुत्रापि लिखितम् अस्ति। किन्तु माघकाव्यं परिशीलितं चेत् तत्र एतादृशः प्रयोगः कृतः न दृश्यते। एतद्वाक्यं तु रघुवंशे दृश्यते। तत्सम्बद्धमेव किञ्चित् अग्रे अस्ति। तद् नावश्यकमिति कृत्वा मया न पठ्यते। एतावता एव अद्यतनं पाठं समापयामः। नमो नमः।